ಶ್ರೀ ವಿಷ್ಣು ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರಂ. ಓಂ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ಯಸ್ಸದ್ವಿರಿದಪಕ್ತ್ರಾದ್ಯಾಃ ಪಾರ್ಷದ್ಯಾ ಪರಸತಂ ವಿಘ್ನಂ ನಿಘ್ನಂದಿ ಸತತಂ ವಿಶ್ವಕ್ಸೇನಂ ತಮಾಶ್ರಯೇ. ವ್ಯಾಸಂ ವಸಿಷ್ಠನಪ್ತಾರಂ ಶಕ್ತೇ ಪೌತ್ರಮಕಲ್ಮಷಂ ಪರಾಶರಾತ್ಮಜಂ ವಂದೇ ಸುಗತಾತಂ ತಪೋನಿಧಿಂ. ವ್ಯಾಸಾಯ ವಿಷ್ಣುರೂಪಾಯ ವ್ಯಾಸರೂಪಾಯ ವಿಷ್ಣವೇ ನಮೋ ವೈ ಬ್ರಹ್ಮನಿಧಯೇ ವಾಸಿಷ್ಠಾಯ ನಮೋ ನಮಃ. ಅವಿಕಾರಾಯ ಶುದ್ಧಾಯ ನಿತ್ಯಾಯ ಪರಮಾತ್ಮನೇ ಸದೈಕರೂಪರೂಪಾಯ ವಿಷ್ಣವೇ ಸರ್ವಜಿಷ್ಣವೇ. ಯಸ್ಯ ಸ್ಮರಣಮಾತ್ರೇಣ ಜನ್ಮ ಸಂಸಾರಬಂಧನಾತ್ ಮುಚ್ಯತೆ ನಮಸ್ತಸ್ಮೈ ವಿಷ್ಣವೇ ಪ್ರಭವಿಷ್ಣವೇ. ಓಂ ನಮೋ ವಿಷ್ಣವೇ ಪ್ರಭವಿಷ್ಣವೇ. ಶ್ರೀ ವೈಶಂಪಾಯನ ಉವಾಚ. ಶ್ರುತ್ವಾ ಧರ್ಮಾಣಶೇಷೇಣ ಪಾವನಾನಿ ಚ ಸರ್ವಶಃ ಯುಧಿಷ್ಠಿರಃ ಸಾಂತನವಂ ಪುನರೇವ ಅಭ್ಯಭಾಷತ. ಯುಧಿಷ್ಠಿರ ಉವಾಚ. ಕಿಮೇಕಂ ದೈವತಂ ಲೋಕೆ ಕಿಂ ವಾಪ್ಯೇಕಂ ಪರಾಯಣಂ ಸ್ತುವಂತಕಂ ಕಮರ್ಚಂತಃ ಪ್ರಾಪ್ನುರ್ಮಾನವಾಃ ಶುಭಂ. ಕೋ ಧರ್ಮಃ ಸರ್ವಧರ್ಮಾಣಾಂ ಭವತಃ ಪರಮೋ ಮತಃ ಕಿಂ ಚ ಮುಚ್ಯತೆ ಜನ್ಮ ಸಂಸಾರಬಂಧನಾತ್. ಶ್ರೀ ಭೀಷ್ಮ ಉವಾಚ. ಜಗತ್ಪ್ರಭುಂ ದೇವದೇವಂ ಅನಂತಂ ಪುರುಷೋತ್ತಮಂ ಸ್ತುವನ್ನಾಮ ಸಹಸ್ರೇಣ ಪುರುಷಃ ಸತೋತ್ಥಿತಃ ತಮೇವ ಚಾರ್ಚಯನ್ನಿತ್ಯಂ ಭಕ್ತ್ಯಾ ಪುರುಷಮವ್ಯಯಂ ಧ್ಯಾಯಂ ಸ್ತುವನ್ ನಮಸ್ಯಂ ಚ ಯಜಮಾನಸ್ತಮೇವ ಚ. ಅನಾದಿನಿಧನಂ ವಿಷ್ಣುಂ ಸರ್ವಲೋಕಮಹೇಶ್ವರಂ ಲೋಕಾಧ್ಯಕ್ಷಂ ಸ್ತುವನ್ನಿತ್ಯಂ ಸರ್ವದುಃಖಾತಿಗೋ ಭವೇತ್. ಬ್ರಹ್ಮಣ್ಯಂ ಸರ್ವಧರ್ಮಜ್ಞಂ ಲೋಕಾನಾಂ ಕೀರ್ತಿವರ್ಧನಂ ಲೋಕನಾಥಂ ಮಹದ್ಭೂತಂ ಸರ್ವಭೂತ ಭವೋತ್ಮವಂ. ಏಷ ಮೇ ಸರ್ವಧರ್ಮಾನಾಂ ಧರ್ಮೋ ಅಧಿಕತಮೋ ಮತಃ ಯದ್ಭಕ್ತ್ಯಾ ಪುಂಡರೀಕಾಕ್ಷಂ ಸವೈರಶ್ಚೇನ್ನರಃ ಸದಾ. ಪರಮಂ ಯೋ ಮಹತ್ತೇಜಃ ಪರಮಂ ಯೋ ಮಹತ್ತಪಃ ಪರಮಂ ಯೋ ಮಹದ್ಬ್ರಹ್ಮ ಪರಮಂ ಯಃಪರಾಯಣಂ. ಪವಿತ್ರಾಣಾಂ ಪವಿತ್ರಂ ಯೋ ಮಂಗಳಾನಾಂ ಚ ಮಂಗಳಂ ದೈವತಂ ದೇವತಾನಾಂ ಚ ಭೂತಾನಾಂ ಯೋ ವ್ಯೇಪಿತಾ. ಯತಃ ಸರ್ವಾಣಿ ಭೂತಾನಿ ಭವಂತ್ಯಾದಿಯುಗಾಗಮೇ ಯಸ್ಮಿನ್ ಚ ಪ್ರಳಯಂ ಯಾಂತಿ ಪುನರೇವ ಯುಗಕ್ಷಯೇ. ತಸ್ಯ ಲೋಕಪ್ರಧಾನಸ್ಯ ಜಗನ್ನಾಥಸ್ಯ ಭೂಪತೆ ವಿಷ್ಣೋರ್ನಾಮ ಸಹಸ್ರಂ ಮೇ ಶೃಣು ಪಾಪಭಯಾಪಕಂ. ಯಾನಿ ನಾಮಾನಿ ಗೌನಾನಿ ವಿಖ್ಯಾತಾನಿ ಮಹಾತ್ಮನಃ ಋಷಿಭಿಃ ಪರಿಗೀತಾನಿ ತಾನಿ ವಕ್ಷ್ಯಾಮಿ ಭೂತಯೇ. ಋಷೀಣಾಂ ಸಹಸ್ರಸ್ಯ ವೇದವ್ಯಾಸೋ ಮಹಾಮುನಿಃ ಛಂದೋ ಅನುಷ್ಠುಪ್ ತಥಾ ದೇವೋ ಭಗವಾನ್ ದೇವಕೀಸುತಃ. ಅಮೃತಾಂ ಬಹೋ ಬೀಜಂ ಶಕ್ತಿರ್ದೇವಕಿನಂದನಃ ತ್ರಿಸಾಮಾಹೃದಯಂ ತಸ್ಯ ಶಾಂತ್ಯರ್ಥೇ ವಿನಿಯುಜ್ಯತೆ. ವಿಷ್ಣುಂ ಜಿಷ್ಣುಂ ಮಹಾವಿಷ್ಣುಂ ಪ್ರಭವಿಷ್ಣುಂ ಮಹೇಶ್ವರಂ ಅನೇಕರೂಪದೈತ್ಯಾಂತಂ ನಮಾಮಿ ಪುರುಷೋತ್ತಮಂ. अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य
श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धो भानुरिति बीजं देवकीनन्दनस्रट्टेति शक्तिः उद्भवक्षोभनो देवैति परमो मन्त्रः शङ्खबृन्नन्दिकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रं रताङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः विश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् सैकतैर्मौतिकानां मालाक्लिप्तासनस्फटिकमणिभिः मौतिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैः उपरि विरचितैः मुक्तपीयूषवर्षैः आनन्देन पुनीयात् हरिणिनगता सङ्गपाणिर्मुकुन्दः भूपादौ यस्य नाभिः वेदसुनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरौद्यौ मुखमपि दहनो यस्य वास्तेमब्धिः अन्तस्तं यस्य विश्वं सुरनरगगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमेतं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्वासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूपृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ससङ्गचक्रं सक्रीडकुण्डलं सवीदवस्त्रं सरसिर्वेक्षणं सहारभक्तस्थलसुगविकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीन अम्बुधश्यामम् आयदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं श्रीकृष्णमाश्रये। ॐ नमो भगवते वासुदेवाय। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्बाहु भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञो अक्षरेव च योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोपश्रीमान् केशवपुरुषोत्तमः सर्वशिवस्तानुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवप्रभुरीश्वरः स्वयंभूः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विदाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकगुप्ताम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी
मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अकत्संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सर्वादिरच्युतः वृषाकविमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्य समात्मा संवितः समः अमोघपुण्डरीकाक्षो विषकर्मा विषाकृतिः रुद्रो बहुसरा बभ्रुः विश्वयोनिचुचिस्रवाः अमृतसासुतस्तानुः वरारोहो महातपाः सर्वगः सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रचतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सगिष्णुर्जगदादिजः अनघो विजयो जेत विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनप्रांशुः अमोघसुशिर्जितः अतीन्द्रः सङ्ग्रहः सर्गो कृतात्मा नियमो यमः वेद्यो वैद्यसदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो श्रीमान् अमेयात्मा महाद्रितृक् महेश्वासो महीभर्ता श्रीनिवाससदां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोवितां पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मष्णशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषस्रग्भि वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अगसंवर्तको वह्निः अनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जन्नुर्नारायणो नरः अशङ्केयो अप्रमेयात्मा विशिष्टशिष्टकृत्सुचिः सिद्धार्थ सिद्धसङ्कल्प सिद्धिसाधनः वृषाहि वृषभो विष्णुः विषपर्वा विषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो प्रगद्रूपः शिविविष्टप्रकाशनः ओजस्तेजो दितिधरः प्रकाशात्मा प्रतापणः रुद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्वहो भानुः शशबिन्दुर्सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नकुशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणः प्राणदो वासवाणजः अपां निधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो
वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवपुरन्दरः अशोकस्तार्णस्तारः शूरः सौरिजनेश्वरः अनुकूलसदावर्तः पत्नीपद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भशरीरभृति महर्दीर्घो वृद्धात्मा महाट्टो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सगः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोमुनो देवः श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्ट तुष्टपुष्टसुपेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मवदुत्तमः वैकुण्ठपुरुषप्राणः प्राणदप्राणवप्रदुः हिरण्यगर्भो शत्रुघ्नः व्याप्तो वायुर्दोक्षजः ऋतुसुदर्शनकालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अणिवण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षामसमीहनः यज्ञयज्ञो महेज्ञश्च कृतसत्रं तदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतस्सुमुखसूक्ष्मः सुशोषक्सुकृतस्सुकृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्सवसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सततक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमि सत्तस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतः पुरुजित् पुरुषोत्तमः विनयो जयो सत्यसन्धो दासार्कः सातुतां पतिः जीवो विनीता साक्षी मुकुन्दो अमितविक्रमः अम्बोनिधि अनन्दात्मा महोदस्योऽन्तकः अजो महार्गस्वाभाव्यः चिदामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपसहस्राध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणकनकाङ्गदी कुख्यो कबीरो गगणः गुप्तचक्रगदाधरः वेदास्वाङ्गो अजितकृष्णः दृढसंघर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् बहहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाकण्ठपरशुः दारुणो द्रिवणप्रदः दिविस्पृक्सर्वदिग्व्यासो वाचस्पतिअयोनिजः त्रिसामासामकः साम निर्वाणं भेषजं विषक् संज्ञातकृतमच्चान्दः निष्ठाशान्तिपरायणम् शुभाङ्गशान्तिदस्रट्टा
कुमुदकोलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्त्वा क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसदानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा चत्कीर्तिर्चिन्नसंशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः सौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशभक्केशिहा हरिः कामदेवः कामपालः कामीकान्तकृदागमः अनिर्देशविष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्महद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः स्तभ्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गतिः सद्गतिः सद्दा सद्बोधिः सत्परायणः सूर्यसेनो यदि श्रेष्ठः सन्निवाससुयामुनः भूतावासो वासुदेवः सर्वासु अनिलोऽनिलः दर्पः दर्पदो दृप्तो युद्धरोता पराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिसदाननः एकोनैकसभक्कं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चन्दनाङ्गदी वीरः विषमशून्यो कृताचिरचलच्चलः अमानीमानधो मान्यो लोकस्वामी तु लोकदृक् सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजोवुषो द्युतिधरः सर्वशस्त्रप्रदाम्बरः भ्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्भेदविदेकपात् समावर्ता निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासा दुरारिहा शुभांगो लोकसारंगः सुनन्दुस्तन्दवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाकृतो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्द पर्जन्यः पावनोऽनिलः अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजित् चतुर्तापनः न्यग्रोधो दुम्बरो स्वत्तः छाणूरान्ध्रनिषूदनः सहस्राचिर्शब्दजिह्वा सप्तैधा सप्तवागणः अमूर्तिरणको चिन्त्यो भयनाशनः अणुर्बृहत्सस्थूलः गुणभृन्निर्गुणो महान् अतिदस्वास्यः प्राग्वंसो वंशवर्धनः
भारभृद्गतितो योगी योगी स सर्वकामदः आश्रमसमनक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्तो नियमो नमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायप्रियार्होर्गः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्गुतविभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तउदभुद्भोक्ता सुगतो नैकुतोऽग्रजः अणिविण्णः सदा वर्षी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कविर्व्ययः स्वस्तिदः स्वस्तिकर्स्वस्ति स्वस्तिबुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमूर्जितशासनः सप्ताधिकः सप्तसः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिनाम्बरः वित्तोत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्री इदमन्युर्भयापकः चतुरस्रोगवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिताङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासप्रजागरः ऊर्ध्वः सत्त्वताचारः प्राणतः प्रणवप्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वं विधेकात्मा जन्ममृत्युजरादिकः भूर्भुवस्वस्थरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञमुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नम् अन्नादयेव च आत्मयोनि स्वयं जातो वैघानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिसपापनासनः शङ्खप्रनन्दकी चक्री सार्गधन्वा गदाधरः तथाङ्गपाणिरक्षोभ्य सर्वोपकरणायुधः ॐ नमीति वनमाली गदी सार्ङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो अभिरक्षतु श्रीवासुदेव अभिरक्षत ॐ नमीति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् एदं तृणीयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो जी भवेत् वैश्योधनतन्त्रः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी च मर्दमाप्नुयात् कामानाप्नुयात् कामी प्रजाति आप्नुयात् प्रजाति चाप्नुयात् प्रजाः भक्तिमान्य सुधोत्थाय शुचित्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नाम् एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रेयमाप्नोति श्रेयः प्राप्नोति नित्यम् न भयं कुचिदाप्नोति वीर्यं तेजश्च विन्दति भवद्भिरोहोति जिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत पीतस्तु मुच्येदापन्नापदः दुर्गाणि तरस्यासु पुरुषोत्तमं तुमन्नाम सहस्रेण नित्यं भक्तिसमन्वितः
वासुदेवात्मसो मृत्युः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनम् न वासुदेवभक्तानाम् अशुभं विद्यते कुचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं स्तवं मदीयानः श्रद्धाभक्तिसमन्वितः उज्जेदात्मा सुखशान्ति श्रीस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्कनक्षत्र कं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण मुदितानि महात्मनः ससुरासुरगन्धर्वं सैक्ष उरगराक्षसं जगद्वशे वर्तते तं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानाम् आचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमं चेतं जगन्नारायणोद्भवम् ओ ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुक् अव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत् चेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रमोव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ नमीति अर्जुन उवाच पद्मविशालाक्ष पद्मनाभ सुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण सोऽधुमिच्छति पाण्डव श्लोकमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमीति व्यासोवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्ते श्रीवासुदेव नमोऽस्तु ॐ नमीति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नामसहस्रकं पठ्यते नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वराणने श्रीराम नाम वराणन ॐ नमः ब्रह्मोवाच नमोस्तनन्ताय सहस्रमूर्तेः सहस्रपादाक्षिशिरोर्भागवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारण ॐ नमः संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्यान् चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ताविषण्णासितलास्त्यभीताः घोरेषु दिव्याषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं मुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्तत् सकलं परस्मै नारायणायेति समर्पयामि इति श्री विष्णुसहस्रनामस्तोत्रं सम्पूर्णम्।